ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे वयं भवामः। समासाश्रयविधिप्रकरणस्यास्य प्रथमः पाठः गतः पाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः घरूपकल्पचेलड्ब्रुवगोत्रमतहतेषु न्योनेकाचो ह्रस्वः इत्यस्य सूत्रस्य आरम्भः कृतः। तस्य च सूत्रस्य तत्र अर्थः अस्माभिः ज्ञातः यत् भाषितपुंस्कात् यः ङी तदन्तस्य अनेकाचः ह्रस्वः स्यात् घरूपकल्पप्रत्ययेषु परेषु चेलडादिषु उत्तरपदेषु च उत्तरपदेषु। तत्र विशिष्टाः विचाराः केचन विहिताः यत् उत्तरपदे इत्यस्य सम्बन्धः प्रत्ययैः नाम अत्र पठितैः त्रिभिः प्रत्ययैः सह न भवति, अपि तु तत्र चेलडादीनि यानि पदानि अत्र वर्तन्ते तैः सह एव उत्तरपदे इत्यस्य सम्बन्धो भवति इति। किञ्च तदेव तत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति उत्तरपदाधिकारे एष नियमः न भवति इति हृदयस्य हृल्लेखे दृढलासेषु इत्यत्र सूत्रे भाष्ये उक्तम् अस्ति। अत्र च ग्रन्थे अस्माभिः तत्र गत्वा एतद्विषये कश्चन न्यायः काचित् परिभाषा अपि पठिष्यते। यत् उत्तरपदाधिकारे तदन्तविधिर्नास्ति तच्च अग्रे स्फुटीभविष्यति इतोपि विस्तरेण। किञ्च स्त्रियाः पुंवद्भाषितपुंसकादनुङ् इत्यादि सूत्रात् भाषितपुंसकात् इति पञ्चम्यन्तम् अनुवर्तते। अत्र एतेषु सूत्रेषु पञ्चम्यन्तस्य तस्य पदस्य अनुवर्तनं यथा स्यात् तदर्थं तत्र भाषितपुंसकात् इति पञ्चम्यन्तं पठितं। षष्ठ्यन्तं तु न पठितं। षष्ठ्यन्तेन अत्र अव्यवस्था स्यात्, सा च अव्यवस्था कथं स्यात् इत्येतस्मिन् विषये अस्माभिः विस्तरेण कश्चन विचारः व्याख्यात्रोक्तः दृष्टः। ततश्च प्रथमस्य उदाहरणस्य आरम्भः कृतः वर्तते। नाम प्रथमस्य उदाहरणस्य सिद्धेः आरम्भः कृतः वर्तते। तस्य उदाहरणस्य एव इदानीम् अस्माभिः अग्रे चिन्तनं करिष्यते। इत्येवञ्च समासाश्रयविधिप्रकरणस्य अधुना द्वितीयः पाठः भवति आरब्धः। समासाश्रयविधिप्रकरणे तत्र अस्मिन् द्वितीयपाठे सूत्रस्यास्य प्रथमम् उदाहरणमादाय वयं प्रवर्तामहे। उदाहरणं वर्तते ब्राह्मणितरा इति। तत्र ब्राह्मणितरा ब्राह्मणितमा इति उदाहरणद्वयं वर्तते साधनीयम्। एकस्य उदाहरणस्य सिद्धिं यदि कुर्मः तर्हि ब्राह्मणितमा इत्यपि उदाहरणम् अत्र सिद्धं भवति। तत्र ब्राह्मणी इत्यस्मात् शब्दात् द्विवचनविभज्योपपदे तर्बीयस्वनौ इत्यनेन तत्र तरप्रत्ययः क्रियते। तत्र व्याख्याता कथयति अतिशायने तरप्तमपौ अर्थात् अतिशायने तमभिष्ठनौ इत्येकं सूत्रं तेन तमपप्रत्ययः विधीयते। अपि च इष्ठन इत्यपि कश्चन प्रत्ययः विधीयते। द्विवचनविभज्योपपदे तर्बीयसुनौ इति तस्य समीपे एव एकं सूत्रं पठ्यते तद्धितेषु। तेन च सूत्रेण अस्मिन्नर्थे अतिशायार्थे तत्र
तरप्रत्ययः विधीयते इति कथयति व्याख्याता। विस्तरेण तु वयं तत्सूत्रं तद्धितप्रकरणे इदं सूत्रद्वयं तद्धितप्रकरणे पठिष्यामः इति। तर्हि ब्राह्मणितरा इत्यत्र द्विवचनविभज्योपपदे तर्वीयसुनौ इति सूत्रानुरोधेन विग्रहः कर्तव्यः भवति इत्थम्। इयम् अनयोः अतिशयेन ब्राह्मणी इति विग्रहः क्रियते। ब्राह्मणी सु इति प्रथमान्तात् द्विवचनविभज्योपपदे तर्वीयसुनौ इत्यनेन सूत्रेण तरप् इति प्रत्ययः क्रियते। तरपः तर इति अवशिष्यते। ततः ब्राह्मणीसु तरा इति एतावतः भागस्य तद्धितान्तत्वात् कृतद्धितसमासाश्च इत्यनेन सूत्रेण प्रातिपदिकसंज्ञा भवति। ततः सुपोधातु प्रातिपदिकयोः इत्यनेन सोर्लुक् भवति। ब्राह्मणी तरा इति स्थितिः लभ्यते। ततः अत्र ब्राह्मणी योऽयं शब्दः सः शब्दः नाम ब्राह्मणी इत्यत्र यस्मात् शब्दात् ङीत् विहितः सः शब्दः भाषितपुंस्कत्वं भजते। अतः पश्यन्तु सूत्रं भाषितपुंस्काद् यो ङी, अत्र भाषितपुंस्काद् विहितः वर्तते ङी ब्राह्मणी इत्यत्र। ञः च विधानम् अर्थात् ङी प्रत्ययस्य च विधानम् अस्माभिः स्त्रीप्रत्ययप्रकरणे पठितं वर्तते, वयं जानीमः। अस्तु, तर्हि तत्र कथयति तदन्तस्य अनेकाचः। तर्हि ङन्तम् अत्र वर्तते ब्राह्मणी इति शब्दस्वरूपं, तच्च अनेकाच् वर्तते। अतः तस्य अनेकाचः ह्रस्वः भवति कदा घरूपादिषु परेषु। अत्र घसंज्ञकः प्रत्ययः तरप्तमपौघः इत्यनेन निष्पन्नः घसंज्ञकः प्रत्ययः परतः अस्ति एव इति कृत्वा ब्राह्मणी इत्यत्र विद्यमानः यः दीर्घः ईकारः तस्य ईकारस्य ह्रस्वादेशः भवति, अर्थात् ह्रस्व इकारादेशो भवति। अतः ब्राह्मणितर इति तत्र शब्दः सिद्धः भवति। ततः स्त्रीत्वम् अत्र विवक्षितम् अस्ति इति कृत्वा तत्र अदन्तत्वात् टाप् भवति। टाबन्तत्वात् उत्पन्नस्य सु इति प्रत्ययस्यापि लोपः भवति। हल्यादिना हल्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इत्यनेन सूत्रेण। अतः ब्राह्मणितरा इति उदाहरणं भवति सिद्धम्। यथा अस्माभिः ब्राह्मणितरा इति रूपं साध्यते, साक्षात् तद्वद् ब्राह्मणितमा इत्यपि रूपं साध्यते। तत्र विग्रहे कश्चन विशेषः। तत्र अतिशायने तमविष्ठनौ इति सूत्रार्थानुरोधेन इयम् आसु अतिशयेन ब्राह्मणी इति द्वयोः एव यदा कस्याश्चित् निर्धारणं कर्तव्यं भवति अथवा अतिशायिता वक्तव्या भवति तदा तरप् इति, यदा बहूनां तत्र मध्ये निर्धारणं कर्तव्यं भवति तदा तमप् इति तत्र एतां व्यवस्थां वयं तद्धितेषु पठिष्यामः। अतः एव अत्र विग्रहः क्रियते इयम् आसु अतिशयेन ब्राह्मणी इति। ब्राह्मणीसु अतिशायने तमविष्ठनौ इत्यनेन तमप्रत्ययः प्रातिपदिकसंज्ञा सुब्लुक् घरूपकल्पप्चेलड् इत्यनेन ह्रस्वः ब्राह्मणितम अदन्तत्वात् टापि सति ब्राह्मणितमा सुप्रत्ययः तस्य पुनः साल्ङ्ग्यादिना लुकि सति ब्राह्मणितमा इति रूपं भवति सिद्धम्। समीचीनम्। इदानीम् अग्रे किं कथयति व्याख्याता तत् पश्यामः। अस्तु, व्याख्यातुः कथनात् पूर्वम् अन्यदपि रूपं साधयेम इति। अथवा ब्राह्मणितम ब्राह्मणी एतद् रूपानन्तरं तृतीयं रूपं
स्वयं वदिष्यति तृतीयस्य रूपस्य। तृतीयं रूपं मूले किम् अस्ति? ब्राह्मणी रूपा। यतः रूप इति कश्चन प्रत्ययः, रूपप इति प्रत्ययः, अतः कृत्वा तृतीयम् एतद् रूपं स्वयमेव अग्रे कथयिष्यति। ततः पूर्वं किं कथयन्नस्ति इति पश्यामः। तत्र कथयति न च तसिलादिष्वा कृत्वशुचः इति एकम् अस्माभिः सूत्रं पूर्वं पठितं किल। इति पुंवत्वेन ङीपो निवृत्तिः शङ्क्या एवं किल। नाम पुंवद्भावः भवतु। अत्र केन अस्माभिः बहुव्रीहिप्रकरणे यत् सूत्रं पठितं तसिलादिष्वा कृत्वशुचः इत्यनेन सूत्रेण। यदि तथा स्यात्, नाम यदि अत्र पुंवद्भावः स्यात् तर्हि तु ब्राह्मणतरा इति रूपं स्यात्। परन्तु तथा अत्र शङ्का न कर्तव्या। कुतः? यतः अस्माभिः तसिलादिष्वा कृत्वशुचः इत्यनेन उक्तस्य पुंवद्भावस्य कश्चन निषेधः अपि तत्रैव बहुव्रीहिप्रकरणे पठितः। स च निषेधः जातेश्च नकोपधायाः इत्यतः आरब्धस्य निषेधस्य परिधौ एव जातेश्च इत्यपि सूत्रम् अन्तर्भवति इति कृत्वा तत्र पुंवद्भावनिषेधः जातेश्च इत्यनेन उच्यते। अतः पुंवद्भावो न भवति इति कृत्वा घरूपकल्पपित्यादि सूत्रेण तत्र अस्माभिः ह्रस्वविधानं कर्तुं शक्यते। नास्ति तत्र ह्रस्वविधानं कर्तुं क्लेशः। अस्तु, अग्रे कथयति ब्राह्मणी रूपा इति। किं कथयति? प्रशंसायां रूपपु इति। तत्र प्रशस्ता ब्राह्मणी इति विग्रहः वक्तव्यः। प्रशस्ता नाम यस्याः सर्वत्र प्रशंसा भवति, नाम स्वकीयेन आचारेण आत्मना ब्राह्मणत्वस्य गुणस्य धारणेन, तत्पालनेन, तद् आचरणेन च या प्रसिद्धा वर्तते ब्राह्मणी, यस्याः प्रशंसा सर्वत्र वर्तते, तादृशी ब्राह्मणी रूपा इत्युच्यते। एवं किल। तत्र प्रशंसायां रूपपु इति किञ्चन सूत्रं तद्धितेषु पठिष्यते। तदेव अत्र व्याख्यात्रा उक्तं प्रशंसायां रूपपु। तेन तत्र रूपप् इति प्रत्ययः क्रियते। ब्राह्मणिषु रूपपु इति स्थितिर्लभ्यते। ततः प्रातिपदिकसंज्ञा सुब्लुक् कृतद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा सुब्लुक्, ततः ब्राह्मणी रूपा इति अवशिष्यते। रूप इति साक्षात् सूत्रे एव प्रत्ययः पठितः रूप इति। घ इत्यस्य तु अस्माभिः उदाहरणद्वयं दृष्टं। रूप इत्यस्य उदाहरणं दृश्यमानं वर्तते। अतः ब्राह्मणी रूप इत्यवस्थायां तदेव घरूप इत्यनेन ब्राह्मणी इत्यस्य ह्रस्वः भवति ञन्तस्य। ब्राह्मणी रूपा इति सिद्ध्यति। ततः टापि सति ब्राह्मणी रूपा सुप्रत्ययः आयाति, तस्य लुक् भवति ब्राह्मणी रूपा इति प्रयोगः सिद्ध्यति। ततः अग्रे वयं सूत्रे कल्प इति प्रत्ययस्य पाठं पश्यन्तः स्मः। तत्र कल्पपु इति प्रत्ययः वस्तुतः भवति। यथा गतः प्रत्ययः रूपप् इति पित् प्रत्ययः, तद्वद् कल्पप् इत्यपि कश्चन पित् प्रत्ययः भवति। अतः अत्र प्रशंसायां रूपप् नैव, अग्रे किं कथयति? ब्राह्मणि कल्पेति ईषदा समाप्तौ कल्पब्देश्यदेशीयरौ इति किञ्चन सूत्रम् अस्माभिः तद्धितेषु पठिष्यते। तेन कल्पप्रत्ययः वर्तते, कल्पप्रत्ययः विधीयते इत्यर्थः। कः तत्र विग्रहः? असमाप्ता ब्राह्मणी, नाम पूर्णतया ब्राह्मणी नास्ति इत्यर्थः।
ब्राह्मणकुले उत्पन्ना वा अथवा तस्यां पूर्णतया ब्राह्मणत्वं नास्ति। कांश्चन एव आचारान् पालयति, कांश्चन आचारान् न पालयति। ब्राह्मणानां ये आचाराः भवन्ति, ये धर्माः भवन्ति, तेषु कांश्चन एव आचारान् पालयति, कांश्चन न पालयति। अतः पूर्णतया एषः ब्राह्मणी नास्ति इति एतस्मिन् अर्थे ईषद् असमाप्तौ। अतः विग्रहे अपि किम् उच्यते? असमाप्ता ब्राह्मणी। कुतः? सूत्रानुरोधेन। सूत्रं कथम्? ईषदसमाप्तौ, ईषद् असमाप्तौ कल्पदेशीयरौ। एवं रीत्या तत्र सूत्रं वर्तते। विस्तरेण तद्धितेषु तत् पठिष्यते। समासाश्रयविधिप्रकरणानन्तरम् अस्माकं तद्धितप्रकरणस्य एव आरम्भः भविष्यति। तर्हि ईषदसमाप्तौ इत्यादिभिः इत्यनेन सूत्रेण कल्पप्रत्ययः। ब्राह्मणीसु कल्पपः कल्प अवशिष्यते, कल्प इति अवशिष्यते, पकारस्य इति संज्ञा भवति। अतः ब्राह्मणी कल्प इति भवति। ब्राह्मणी कल्प इत्यवस्थायां तदेव सुप्रत्ययः आयाति, तस्य प्रातिपदिकसंज्ञत्वात् लुक् भवति सर्वं। ब्राह्मणी कल्प इत्यवस्थायां कल्पचेल इत्यादि सूत्रेण ह्रस्वः। ब्राह्मणी कल्प अदन्तत्वाट्टापि सति ब्राह्मणी कल्पा इति प्रयोगः भवति सिद्धः इति। एतावत्पर्यन्तं तत्र इतः पूर्वं त्रिविधाः प्रत्ययाः ये सूत्रे पठिताः, तेषु प्रत्ययेषु परेषु घरूपकल्पप्सु प्रत्ययेषु परेषु अस्माभिः क्रमशः उदाहरणानि इमानि दृष्टानि। 4 उदाहरणद्वयं घ संज्ञकस्य प्रत्ययस्य, ततश्च एकमुदाहरणं तत्र रूपप्रत्यये परतः, उदाहरणान्तरञ्च कल्पप्रत्यये परतः अस्माभिः दृष्टम्। ततः अग्रे वयं सूत्रे कांश्चन शब्दान् पश्यामः। ततः अग्रे शब्दः वर्तते चेलट् इति। तत्र सूत्रे तु सन्धिवशात् चेलड् इति श्रूयमाणं वर्तते। वस्तुतः सः शब्दः वर्तते चेलट् इति, टित् शब्दः सः भवति। तर्हि तत्र अग्रे उच्यते व्याख्यात्र ब्राह्मणी चेली इति। तत्र ब्राह्मणी चेली इति तत्र रूपं निर्मातव्यं वर्तते। कथयति चिलवसने इति कश्चन धातुः, तस्मात् अचि। चिलवसने इति यः धातुः वर्तते तस्मात् अचि अर्थात् अच् प्रत्ययः विधीयते। नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इत्यनेन सूत्रेण पचादित्वात् अच्। एवं किल? चिल चिल इति लकारान्तः धातुः। चिल तत्र धातोः गुणः पुगन्तलघुपदस्य च इत्यनेन चेल् चेला इति भवति। कथयति तस्मात् अचि चेलडिति पचादौ पठितं। पुनश्च अच प्रत्ययान्तस्तु वर्तते एव, पुनः टित्वेन अस्य शब्दस्य पाठः पचादिगणे कृतः वर्तते इत्यर्थः। अच प्रत्ययेन तु अयं शब्दः सिद्धः एव सत्यं, परन्तु पचादिगणे अस्य टित्वेन पाठः कृतः वर्तते। अत्र अनुबन्धः स्थापितः टकारः। कुतः? टिड्ढाणाय इत्यादिना सूत्रेण तत्र ज्ञीपः प्रसक्तिः यथा स्यात्, ब्राह्मणी चेली इत्यादीनि रूपाणि यथा सिद्ध्येयुः तदर्थं। समीचीनम्। अस्तु, इदानीं तत्र अस्य रूपसिद्धिं पश्यामः ब्राह्मणी चेली इत्यस्य पदस्य। तत्र निन्दितम् आचरणं या करोति तादृशी
ब्राह्मणी उच्यते, ब्राह्मणी चेली। एतादृशः अर्थः कथं लभ्यते इति एतं विषयं मूले अग्रे स्वयमेव ग्रन्थकारः पठिष्यति। सद्यः भवन्तः इदं चिन्तयन्तु यत् ब्राह्मणी चेली अर्थात् का, यस्याः आचरणं सम्यक् नास्ति, ब्राह्मणत्वविरुद्धम् आचरणं वर्तते अथवा आचारविरुद्धम् आचरणं यस्याः वर्तते, तादृशी ब्राह्मणी चेली इत्युच्यते। समीचीनम्। अस्तु, तर्हि अत्र चेलशब्दः अस्माभिः निर्मितः। ततः अत्र ब्राह्मणी इत्यस्य ब्राह्मणी चेलशब्दः टिदन्तः खलु, अतः तत्र वस्तुतः टित्वात् टिड्ढाणयद्वये सजदग्नये मात्र च तय ठक् ठैं कैं कोरपः इत्यनेन सूत्रेण ङि भवति, चेली इति सिद्ध्यति। अतः विग्रहः कथं क्रियते, ब्राह्मणी चासौ चेली च इति। इत्यवस्थायाम् अत्र अस्माभिः तत्पुरुषसमासप्रकरणे सूत्रं पठितं, कुत्सितानि कुत्सनैः इति मूले स्वयमेव कथयिष्यति। तेन सूत्रेण अत्र तत्पुरुषसमासो भवति। एवं किल। अतः अत्र ब्राह्मणी चेली, तदेव ब्राह्मणीसु चेलीसु इति आसीत् खलु, अतः ब्राह्मणी चेली सुब्लुकः अनन्तरं समासः प्रातिपदिकसंज्ञा नैव अलौकिकविग्रहानन्तरं समासः प्रातिपदिकसंज्ञा सुब्लुक, ब्राह्मणी चेली इति आयाति। तर्हि अत्र चेली इति शब्दः कस्मात् सिद्धः, चेलट् इति शब्दात् सिद्धः, अर्थात् चेलट् इति शब्दः तत्र मूलशब्दः वर्तते। अतः घरूप कल्प चेलट् इत्यादिना सूत्रेण चेलटि परतः अर्थात् नाम चेलट् इत्यनेन शब्देन सिद्धे चेली इति शब्दे परतः ब्राह्मणी इत्यस्य ह्रस्वः भवति। अतः ब्राह्मणी चेली इति सिद्धं भवति। तर्हि ब्राह्मणी चेली इत्यस्मात् शब्दात् सुप्रत्ययः आयाति, तस्य स्वरलोपः भवति, कुतः ञन्तम् अस्ति इति कृत्वा अतः ब्राह्मणी चेली इति रूपं सिद्धं भवति। आचारविरुद्धं निन्दितम् आचरणं या करोति सा ब्राह्मणी चेली इत्यर्थः। अस्तु, अग्रे व्याख्याता किमपि कथयन्नस्ति वा? किं कथयति? इत्यादीति, नाम ब्राह्मणी मता, ब्राह्मणी हता। परन्तु गोत्रशब्दं तु न कथितवान्। मूले उक्तम् अस्ति। मूले किम् उक्तं? ब्राह्मणी भुवा, ब्राह्मणी गोत्रा, चेलट् एतदनन्तरं किम् अस्ति? चेलट् एतदनन्तरं ब्रुव इति अस्ति खलु, सत्यं। तदनन्तरं गोत्र अस्ति। मूले दीक्षितेन कथम् उदाहरणानि लिखितानि? ब्राह्मणी ब्रुवा इति सः प्रथमतया उक्तवान्, ब्राह्मणी गोत्रा इति अनन्तरम् उक्तवान्। सूत्रक्रमेणैव उदाहरणानि वक्तव्यानि वस्तुतः। सूत्रे चेलट् इति शब्दानन्तरं ब्रुव इति शब्दः पठितः, अतः ब्राह्मणी ब्रुवा इति उदाहरणम् आदौ वक्तव्यं। ततः परं सूत्रे गोत्र इति शब्दः पठितः, अतः ब्राह्मणी गोत्रा इति उदाहरणं खलु वक्तव्यं। परन्तु मूले किञ्चित् इतस्ततः जातम् अस्ति। यद्यपि तेन अस्तु, चिन्ता नास्ति, तथापि यथा सूत्रक्रमम् एव उदाहरणानि सर्वत्र ददाति ग्रन्थकारः, अतः अत्रापि दातव्यानि खलु। अस्तु, कदाचित् पाठभेदे तत्र इतस्ततः अपि भवितुम् अर्हति। अस्माकं लक्ष्यं तु सूत्रानुरोधेन तत्र उदाहरणानां सिद्धिः इत्येव। अस्तु, तर्हि अग्रिमः शब्दः ब्राह्मणी तत्र गोत्र इति शब्दः वर्तते। चेलट् इति शब्दानन्तरं कः शब्दः दृश्यते? गोत्र इति शब्दः दृश्यते। अतः वयम् उदाहरणं साधयामः ब्राह्मणी गोत्रा इति। ततः परमेव एतं व्याख्यातारं द्रक्ष्यामः। अस्तु, तर्हि ब्राह्मणी गोत्रा इति सत्यं। चेलड अनन्तरं नैव
सत्यं गोत्रशब्दः एव अस्ति खलु चेलट् अनन्तरं नैव ब्रुव इति शब्दः अस्ति सत्यं ब्रुव इति आदौ साधनीयः चेलड् ब्रुव गोत्र चेलड् ब्रुव चेलड् गोत्र सत्यम् अहमेव भ्रान्तः अतः सम्यक् ग्रन्थकारेण सम्यक् लिखितं सूत्रमपि सम्यक् अस्ति अपि च उदाहरणानि अपि यथाक्रमं दत्तानि सन्ति समीचीनं चेलड अनन्तरं ब्रुव इति अस्ति अतः ग्रन्थकारेण ब्राह्मणी चेली एतदनन्तरं ब्राह्मणी ब्रुवा इति उदाहरणमस्ति प्रस्तूयमानम् समीचीनं तर्हि ब्राह्मणी ब्रुवा इत्येतस्मिन् विषये व्याख्याता अग्रे कथयिष्यति व्याख्यात्रा तत्र आदौ किमुक्तं पश्यन्तु इत्यादि इति उपरि उक्तं खलु उपरि इत्यादि इति क्व उक्तं ब्राह्मणी गोत्र एतदनन्तरम् इत्यादि इति उक्तं अस्तु नाम सा ब्राह्मणी मता ब्राह्मणी हता इत्यादीनि अन्यानि अपि उदाहरणानि अवगन्तव्यानि परन्तु तत्र ब्राह्मणी ब्रुवा ब्राह्मणी गोत्र इत्यपि खलु अन्तर्भवति तदपि वक्तव्यम् अस्तु वयं मूलं गृहीत्वा सर्वाणि उदाहरणानि दृष्ट्वा ततः परं ब्रूञः इति इत्यतः आरभ्य व्याख्यात्रा यः विचारः उच्यमानः अस्ति तं विचारं प्रविशामः अस्तु तर्हि ब्राह्मणी ब्रुवा इति साधनीयम् अस्ति तत्र किं कथयति इति चेत् ब्रूञः विषये अग्रे कथयन्नस्ति पश्यन्तु ब्राह्मणी ब्रुवा इति मूले उदाहरणं लिखित्वा ततः परं ब्राह्मणी गोत्र इत्यादि इति उक्त्वा ततः परं ब्रुव इति शब्दस्य विषये कश्चन विशेषः अस्ति उच्यमानः तत्र व्याख्यात्रा तु परिगणनं कृतम् इत्यादि इति अर्थात् ब्राह्मणी मता ब्राह्मणी हता इति अस्तु तानि सर्वाणि उदाहरणानि वयं साधयिष्यामः ततः परं सूत्रक्रमानुरोधेन यदुदाहरणम् इदानीं चेलट् एतस्मात् एतस्य शब्दस्य उदाहरणानन्तरं यदुदाहरणम् अधुना उपस्थितं वर्तते ब्रुव इति तत्र नाम ब्रुव इति शब्दम् आदाय ब्राह्मणी ब्रुव तत्र कश्चन विशेषः अस्ति पठनीयः किं कथयति ब्रूञ इति मूले पश्यन्तु पूर्वमेकम् उदाहरणं त्यक्तम् अस्ति ब्राह्मणी गोत्र इत्यादि तद्वयं पश्चात् द्रक्ष्यामः अधुना यः विचारः अत्र उच्यमानः वर्तते सः विचारः ब्रू इति धातोः सन्दर्भे अस्ति समीचीनं किं कथयति ब्रूञः पचाद्यचि नाम पचादि गणे तत्र अस्य धातोः पाठात् अच् प्रत्ययः भवति समीचीनं वच्यादेशगुणयोः अभावोऽपि निपात्यते नाम अत्र अस्य ब्रूञः स्थाने एकं सूत्रं वर्तते ब्रुवो वचिः इत्यनेन सूत्रेण वचि इति आदेशः न भवति एवं किल अपि च गुणः गुणयोः वच्यादेशगुणयोः वच्यादेशश्च गुणश्च वच्यादेशगुणौ तयोः वच्यादेशगुणयोः अभावः अपि निपात्यते नाम तयोः अत्र अभावः अपि भवति अत्र सूत्रमेकम् अस्माभिः पठिष्यते अग्रे ब्रुवो वचिः तेन सूत्रेण वचि इति आदेशः भवति सः आदेशः अत्र प्राप्तः भवति परन्तु सः आदेशः तस्य आदेशस्य अभावः अत्र निपात्यते इति अपि च गुणः अपि नाम ब्रू इत्यत्र ब्रूञ इत्यत्र उ इति यः वर्तते तस्य गुणस्य अभावः अपि अत्र निपात्यते इति एवञ्च अत्र ब्रुव इति शब्दः एव अत्र अस्माभिः साध्यते समीचीनम् अत्र तर्हि ब्रू अचि ब्रू इत्यस्मात् अच् इति प्रत्ययः यः विधीयते नन्दीग्रहि पचादिभ्यो ल्युणिन्यचः तर्हि अचि प्रत्यये सति
अत्र ब्रू इति धातुः कः ब्रूञ इति तस्य किम् अवशिष्यते ब्रू इति तस्य स्थाने उवङादेशः भवति तत् सूत्रम् अस्माभिः पूर्वं पठितम् अस्ति अचिष्णुधातु भ्रुवाङ् युवोर्यङु इत्यनेन सूत्रेण उवङादेशः भवति उवङादेशे सति बृ उव् अ किं जायते ब्रुव इति जायते ब्रुव इति अदन्तत्वात् टापि सति ब्रुवा इति सिद्ध्यति समीचीनं ब्रुवा इत्यस्य सिद्धिः यदा भवति तत्र वच्यादेशः वचि इति आदेशः अपि च गुणस्य अभावः च यदा निपात्यते नाम एतद्वयं कार्यमत्र यदा न भवति तदा ततः परम् उवङादेशे सति ब्रुव इति शब्दात् टापि सति ब्रुवा इति शब्दे सिद्धे ततः परम् अत्र अस्माभिः विग्रहः क्रियते कथं ब्राह्मणी चासौ ब्रुवा च इति अलौकिकविग्रहः भवति ब्राह्मणी सु ब्रुवा सु इत्यवस्थायां तदेव अत्र अस्यापि उदाहरणस्य अर्थः निन्दिता ब्राह्मणी इत्येव भवति इति अग्रे कथयिष्यति मूले स्वयमेव इत्युक्तमेव अतः तत्र कुत्सितानि कुत्सनैः इत्यनेन समासः भवति इत्यपि स्वयमेव कथयिष्यति तेन सूत्रेण अत्र समासः भवति प्रातिपदिकसंज्ञा सुबुलुक् ब्राह्मणी ब्रुवा इति भवति ब्राह्मणी ब्रुवा इत्यवस्थायां तत्र घरूपकल्पप् चेलड् ब्रुव इत्यादिना सूत्रेण ब्राह्मणी इत्यस्य ञन्तस्य अनेकाचः भाषितपुंसकात् विहितस्य यः ङी तदन्तस्य अस्य अनेकाचः ह्रस्वः भवति अतः ब्राह्मणी ब्रुवा इति सिद्ध्यति ततः सुप्रत्ययः आयाति तस्य लुक् भवति ब्राह्मणी ब्रुवा इति रूपम् अस्माकं सविधे उपलब्धं भवति समीचीनं ततः परम् अत्र नाम अस्तु रूपं तु सिद्धं व्याख्यात्रा किम् उक्तम् आं व्याख्यात्रा तदेव उक्तं ब्रूयधातोः अचिकृते अर्थात् पचाद्यचिकृते ब्रुवोवचिः इति वच्यादेशस्य लघूपधगुणस्य च अभावः निपात्यते इत्यर्थः नाम लघुपदगुणोऽपि अत्र न भवति ब्राह्मणी ब्रुवा इति रूपं सिद्ध्यति इत्यर्थः समीचीनं ततः अग्रे कः शब्दः अस्ति सूत्रे किम् उदाहरणम् अस्माभिः साधनीयं वर्तते तत् पश्यामः आम् अधुना अग्रिमः शब्दः वर्तते गोत्र इति तस्य उदाहरणं दीयते ब्राह्मणी गोत्रा इति तत्र ब्राह्मणी चासौ गोत्रा च अस्यापि उदाहरणस्य अर्थः निन्दिता ब्राह्मणी इत्येव नाम या ब्राह्मणी आचारहीना वर्तते आचारात् पतिता वर्तते सा ब्राह्मणी निन्दिता ब्राह्मणी इत्युच्यते तत्र नन्दीग्रहिपचादिभ्यो नैव अत्र तु तादृशगोत्रशब्दस्य साधनस्य अपेक्षा नास्ति गोत्रशब्दः आदौ एव सिद्धः वर्तते अतः ब्राह्मणी चासौ गोत्रा च गोत्रशब्दात् टापि सति स्त्रीत्वविवक्षायां तत्र इत्थं विग्रहः क्रियते ब्राह्मणी चासौ गोत्रा च ततः तदेव कुत्सितानि कुत्सनैः इत्यनेन सूत्रेण समासः भवति लौकिकविग्रहानन्तरम् अलौकिकविग्रहानन्तरं च प्रातिपदिकसंज्ञा सुब्लुक् ब्राह्मणी गोत्रा इति लभ्यते ततः घरूपकल्पप्चेलड् ब्रूव गोत्रा इत्यादिना सूत्रेण ब्राह्मणी इति ञन्तस्य ह्रस्वः भवति ब्राह्मणी गोत्रा इति ब्राह्मणी गोत्रा इति आयाति ततः टावन्तत्वात् सोर्लुकि सति ब्राह्मणी गोत्रा इति रूपं सिद्ध्यति समीचीनम् अग्रे किम् उक्तवान् इत्यादि इति उक्तवान् वस्तुतः ब्राह्मणी गोत्रा अत्र कश्चन भ्रमः जातः आसीत् मम तस्य स्पष्टीकरणम् अधुना करोमि वस्तुतः ब्राह्मणी गोत्रा इत्यत्र नाम ब्रूयः विषये यद् अग्रे उक्तं खलु
तत्र ब्राह्मणी गोत्रा इत्यादि इति आदौ उक्तं, ततः परं ब्रूयः विषये उक्तं। तद् पूर्वं यदि उच्यते स्म तर्हि इतोपि सम्यक् भवति स्म। आदौ यतः ब्रूवशब्दः पूर्वमागतः अस्ति सूत्रे, अतः ब्रूयः पचाद्यचि वच्यादेशगुणयोरभावोऽपि निपात्यते इति वचनं पूर्वम् उक्त्वा तदनन्तरं ब्राह्मणिगोत्रा इत्यादि इति वक्तव्यं। वस्तुतः क्रमः सः। तथापि अस्तु, एषः ग्रन्थकारः अपि स्वकीयग्रन्थस्य रचने स्वतन्त्रः, अतः तथापि क्रमानुसारं तथा औचित्यं सङ्गतिः च स्यात् इति भाति, तावदेव। अस्तु, तथापि भवन्तः तत्र भ्रमं न प्राप्नुवन्तु इति कृत्वा विशेषेण अत्र किञ्चित् मया उक्तं, तावदेव। इत्यादि अधुना कथयति कः व्याख्याता। इत्यादि इति ब्राह्मणि मता, ब्राह्मणि हता। तत्र गोत्रे एतद् शब्दानन्तरं वयं सूत्रे पश्यन्तः स्मः मत इति शब्दं, तस्य उदाहरणं मूले तु न दत्तम्, इत्यादि इत्यनेन तत्र साधितं। नाम इत्यादि नाम अवशिष्टानि यानि उदाहरणानि सन्ति तानि अपि एवमेव अवगन्तव्यानि इति। एवं किल। तर्हि तत्र ब्राह्मणी मता, ब्राह्मणी चासौ मता च, एवं विग्रहः भवति। कुत्सितानि कुत्सनैः पूर्ववत् समासः। हता इत्यत्रापि ब्राह्मणी हता इत्यत्रापि ब्राह्मणी चासौ हता च इति पूर्वदेव कुत्सितानि कुत्सनैः इत्यनेन समासः भवति। उदाहरणद्वयस्यापि अर्थः तदेव। निन्दिता ब्राह्मणी, आचारविरुद्धा या ब्राह्मणी भवति सा ब्राह्मणी, यस्याः कर्म निन्दितं भवति इत्यनयोः उदाहरणयोः अपि स एव अर्थः भवति इत्यर्थः। समीचीनम्। आम्, तर्हि अनयोः अपि रूपसिद्धिः पूर्वदेव। टावन्तत्वात् सुप्रत्ययः आयाति, तस्य लोपः भवति। घरूपकल्पचेलड्ब्रुव इत्यादिना सूत्रेण तत्र हतशब्दे परतः मता इति शब्दे परतः हता इति शब्दे च परतः तत्र ह्रस्वः भवति। अतः ब्राह्मणि हता इति रूपं सिद्धं भवति, ब्राह्मणि मता इति च रूपं सिद्धं भवति इत्यर्थः। समीचीनं। ततः अग्रे किं कथयति नाम, अस्माभिः अत्र सर्वत्र एकः विशिष्टः अर्थः स्वीकृतः, भवन्तः दृष्टवन्तः। चेलड् इत्यतः आरभ्य एतावत्पर्यन्तं सर्वत्र कुत्सितार्थः नाम निन्दितार्थः इत्येव अर्थः स्वीकृतः। ब्राह्मणि चेली इत्यस्यापि, ब्राह्मणि ब्रुवा इत्यस्यापि, ब्राह्मणि गोत्रा इत्यस्यापि, ब्राह्मणि मता इत्यस्यापि, ब्राह्मणी हता इत्यस्यापि। स च अर्थः कथं? तदर्थं कथयति व्याख्याता। चेलडादीनीति अर्थात् मूले द्रष्टव्यं। मूले किमुक्तं पश्यन्तु, अग्रिमां पङ्क्तिं पश्यन्तु। चेलडादीनि वृत्तिविषये कुत्सनवाचीनि, चेलडादयः यत्र शब्दाः ये पठिताः वर्तन्ते, अथवा चेलडादीनि यानि शब्दस्वरूपाणि पठितानि वर्तन्ते, तानि वृत्तिविषये, वृत्तिः नाम का इति वयं जानीमः। प्रकृते तत्र तद्धितवृत्तिः प्रचलति न वा? यद्यपि समासाश्रयप्रकरणं वयं पठन्तः स्मः, परन्तु समासाश्रयप्रकरणे समासम् आश्रित्य कार्याणि अत्र जायमानानि वर्तन्ते। न, चेलटि इत्यतः आरभ्य तु समासवृत्तिरेव अस्ति। सत्यं सत्यं सत्यं। तद्धितवृत्तिस्तु आरम्भ उदाहरणत्रयविषये आसीत्, घ रूप कल्प इति। आम्, यतः तत्र ते त्रयः अपि प्रत्ययाः तद्धितप्रत्ययाः, अतः तद्धितवृत्तिः तत्र आसीत्। चेलटि इत्यतः तु समासवृत्तिरेव अस्ति। समीचीनं। तर्हि किं कथयति? वृत्तिविषये नाम प्रकृते समासवृत्तिः जायमाना वर्तते इति कृत्वा वृत्तिविषये नाम वृत्तौ यदा एतेषां चेलडादीनां प्रयोगः भवति तदा कुत्सनवाचीनि नाम इमानि कुत्सनवाचीनि भवन्ति इत्यर्थः। कुत्सनं नाम तदेव निन्दनम्।
अतः कथयति तैः कुत्सितानि कुत्सनैः इति समासः। नाम कुत्सनवाचिभिः एतैः सह तत्र कुत्सनैः समासः भवति। नाम कुत्सिता का वर्तते, अत्र ब्राह्मणी वर्तते। अतः किञ्च वृत्तिविषये एते चेरडादयः शब्दाः कुत्सनवाचकाः वर्तन्ते। अतः कुत्सनवाचकैः सह एतैः सह ब्राह्मण्यादीनां कुत्सितानां शब्दानां समासः भवति इत्यर्थः। समीचीनं। किं कथयति अग्रे, व्याख्यातारमपि पश्यामः। समासवृत्तिविषये चेलड् ब्रुवगोत्रमतहताः इत्युत्तरपदानि कुत्सनवाचीनि कृत्वा कुत्सितानि कुत्सनैः इति कर्मधारयसमासः इत्यर्थः। अतः एव सर्वत्र अत्र निन्दितार्थः स्वीकृतः। समीचीनम्। इति कश्चन अत्र अस्ति विशेषः। किमसौ सिद्धान्तः भाष्यात् स्वीकृतः वा इति अस्माभिः एकवारं भाष्यं शक्यते द्रष्टुं। भाष्ये किमुक्तं, नीग्रहणं किमर्थम्, अनेकाचो ह्रस्वः इति ईयत्युच्यमाने खट्वतरा मालातरा अत्रापि प्रसज्येत् नैतदस्ति प्रयोजनं भाषपुंसकादित्युच्यते। अस्तु, अत्र भिन्नः विचारः। स्वाङ्गाच्चेतो मानिनी इति स्त्रियां वर्तते शेषप्रकृत्यर्थं, तर्हि नीपग्रहणं कर्तव्यं नद्या शेषस्यान्यतरस्याम्। अन्तरेणापि नीपग्रहणं प्रक्लृप्तः शेषः। अस्तु, शेषग्रहणं चापि शक्यम् अकर्तुम्। एकक्षणं, घरूपकल्पचेरड् इति खलु उक्तं। यद्येवं लक्ष्मीतरा तन्त्रितरा इति न सिद्ध्यति, लक्ष्मीतरा तन्त्रितरा। अग्रे किम्, एवं हि सौ नागाः पठन्ति घातिषु नद्याः ह्रस्वे कृन्नद्याः प्रतिषेधः। भाष्ये तु अयं सिद्धान्तः मया न दृश्यमानः वर्तते। स्थानान्तरे अयं सिद्धान्तः दृष्टः स्यात् यदि वक्तुं न शक्यते। कः सिद्धान्तः नाम एतत् किं, चेरडादीनि वृत्तिविषये कुत्सनवाचीनि इति यः सिद्धान्तः उक्तः, सः सिद्धान्तः अस्मिन् सूत्रे नाम घरूपकल्पचेरड् इति सूत्रे अहं न पश्यन्नस्मि। तर्हि अयं सिद्धान्तः ग्रन्थकारेण केन आधारेण स्वीकृतः इति चेत् काशिकां पश्यामः। तर्हि गत्वा काशिकायां किमुक्तं, काशिकायां घरूपकल्पचेरड् इति सूत्रम् एवं तत्र इत्थमुच्यते। किमुच्यते, घरूपकल्पचेलड् ब्रुवगोत्रमतहत इत्येतेषु परतः भाषितपुंसकात् परो यः ङी प्रत्ययः तदन्तस्य अनेकाचः ह्रस्वः स्यात्। घ ब्राह्मणितरा ब्राह्मणितमा, रूप ब्राह्मणिरूप, कल्प ब्राह्मणिकल्प, चेलट् ब्राह्मणिचेली, ब्रुव ब्राह्मणिब्रुव, गोत्र ब्राह्मणिगोत्र, मत ब्राह्मणिमता, हत ब्राह्मणिहता। अग्रे कथयति, घरूपकल्पाः प्रत्ययाश्चेलडादीन्युत्तरपदानि। अस्तु, तदा अस्माभिः व्याख्यातं। ब्रुव इति ब्रवीतीति ब्रुवः पचाद्यजि वच्यादेशो गुणश्च निपातनान्न भवति, तदपि पठितं। ञः इति किं, दत्तातरा गुप्तातरा अनेकाचः इति किं, नद्याः शेषस्यान्यतरस्याम् इत्युक्तम्। तर्हि अयं विचारः काशिकायामपि न दृश्यते। काशिकायाः व्याख्यासु द्रष्टुं शक्यते इति तत्र कथयति। जिनेन्द्रबुद्धिः कथयति। किं कथयति, चेलड् भृगुगोत्रशब्दानां कुत्सार्थत्वात्। ओहो, एते शब्दाः कुत्सार्थे उपयुज्यन्ते। कुत्सितानि कुत्सितनैः, एतत् कः कथयन्नस्ति, काशिकायाः व्याख्याता कथयन्नस्ति। समीचीनं। चेलड् ब्रुव नाम मूलतः एषः विचारः दीक्षितस्य न इति भवन्तः अपि अवगच्छन्तु। काशिकायाः व्याख्यातृभिः एते सर्वेपि विचाराः पूर्वं चर्चिताः सन्ति इत्यर्थः।
किं कथयति चेलडबृवगोत्रशब्दानां कुत्सार्थत्वात् नाम एते शब्दाः कुत्सार्थत्वेन उपयुज्यन्ते वाङ्मये अतः कुत्सार्थत्वात् कुत्सितानि कुत्सनैः इति समासः नाम तेन समासः भवति इत्यर्थः। अग्रे कथयति चेलडबृवगोत्रशब्दानामेव सः परिगणनं कुर्वन्नस्ति। अग्रे कथयति मतहतशब्दाभ्यां तु विशेषणं विशेषेण बहुलम् इत्यनेन तत्र सर्वत्र सः कुत्सितानि इति ग्रहणं न कुर्वन्नस्ति। कः जिनेन्द्रबुद्धिः इति न्यास इति प्रसिद्धा काचित् व्याख्या काशिकायाः। सः कथयति मतहतशब्दाभ्यां तु तत्र कुत्सितार्थः नास्ति, तत्र तु विशेषणं विशेषेण बहुलम् इत्यनेन समासः वक्तव्यः इत्यर्थः। अतः कुत्सितार्थः ब्राह्मणीमता इत्यस्य ब्राह्मणीहता इत्यस्यापि कुत्सितार्थः अस्ति इति वक्तुं न शक्यते। तत्र तस्य अपरस्य विदुषः भिन्नः अर्थः वर्तते। एतेन तु किमुक्तं चेरडादीनि वृत्तिविषये नाम चेरडादीनां सर्वेषामपि ग्रहणं कृतवान् ग्रन्थकारः भट्टोजिदीक्षितः। अस्तु, अग्रे किं कथयति सः जिनेन्द्रबुद्धिः चेलडिति पचादौ पठ्यते टकारः। अस्तु अग्रे तत्र भिन्नः। अस्तु, पदमञ्जरीकारः किं कथयति तदपि एकवारं पश्यामः। पदमञ्जरीकारः कः? हरदत्तः। सः कथयति चेलादीनां वृत्तिविषये कुत्सनवचनत्वात् तैः कुत्सितानि कुत्सनैः इति समासः। ज्ञः इत्यत्र ज्ञाश्छन्दसि बहुलम् इत्यादिवत् आगमः प्राप्तः सौत्रत्वान् न कृतः। अस्तु हरदत्तः तत्र सर्वेषामपि कुत्सनत्वमेव स्वीकुर्वन् अस्ति। अतः प्राचीनेषु अपि कश्चन मतभेदः दृश्यते। भवतु नाम सर्वेषां मतं दृष्ट्वा इदानीम् अस्माभिः तु अत्र सद्यः कौमुदी या पठ्यमाना वर्तते तदनुसारं तु चिन्तनं कृतमेव, तथापि विशिष्टा जिज्ञासा या वर्तते तस्याः उपशमनाय इदमुच्यते। सकृत् अत्र नागेशः किं कथयति तद् एकवारं वयं पश्यन्तः स्मः। नागेशः घरूपकल्पप इति सूत्रस्य कथनसमये अहं व्याख्यानं कृतवान्। किं कथितवान् इति पश्यामः। घशब्देन तरतमौ अस्तु प्रत्ययेषु इति कुत्र उक्तं? पूर्वमुक्तं खलु। लेखग्रहणेन उत्तरपदाधिकारे क्वचित् प्रत्ययग्रहणे तदन्त अग्रहणज्ञापनादिति भावः। ननु निम्बी वदरी आमलत्यादयो भाषपुंसकाः इति न पदान्तसूत्रभाष्यात् लभ्यते इति अरुचेराः कुवलीति अस्तु भाषपुंसकात् न सम्बध्यते। अस्तु नाम अयं विचारः न कृतः, अविशेषत्वान् न कृतः स्यात्। भवतु नाम। अस्तु, तर्हि प्राचीनेषु अपि तत्र कश्चन भेदः वर्तते न्यासे मञ्जर्यां च। तर्हि हरदत्तः प्राचीनेषु प्रसिद्धः, यद्यपि न्यासकारः कः? जिनेन्द्रबुद्धिः। तत्र पदमञ्जरीकारः कः? हरदत्तः। यथा नव्ये तावत् सिद्धान्तकौमुद्याः प्रसिद्धं व्याख्यानद्वयं श्रूयते किल, बालमनोरमा तत्त्वबोधिनी च। तद्वद प्राचीनेषु काशिकायाः अतीव प्रामाणिकव्याख्यानद्वयं भवति। किं? न्यासव्याख्यानं पदमञ्जरीव्याख्यानं च। अनयोः विषये पूर्वमपि मया सकृदुक्तम् एव वर्तते, परन्तु एतादृशसन्दर्भेषु यदा सिद्धान्तः भाष्ये साक्षात् अस्माभिः न दृश्यते तदा एते एव ज्येष्ठाः विद्वांसः अस्माभिः सकृद्द्रष्टव्याः भवन्ति, काशिकाकारादयः अथवा नागेशादयः। तेन अस्माकं स्पष्टता भवति, तावदेव। न दीक्षितवचनं वयं न विश्वसीमः इति नास्ति, तत्रापि विश्वासः वर्तते, परन्तु भाष्यविरुद्धं तु सर्वदा त्यक्तव्यं भवति, यथा सः स्वयमेव त्यजति, अतः वयमपि त्यजामः। भाष्यविरुद्धं दीक्षितेन न लिखितम् अस्ति इति नास्ति, दीक्षितेन पर्याप्तं लिखितम् अस्ति। तत्र नागेशः तस्य उपचारं करोति, अतः नागेशः तत्र अस्माकं प्रमाणं भवति। यथा बहुषु तत्र अस्माभिः वार्तिकेषु पूर्वं पठितं विकल्पग्रहणं वार्तिके भाष्ये नोक्तं, परन्तु एषः आरभते, दीक्षितः आरभते।
तत्र अनुक्षणमेव नागेशः कथयति इदं तु भाष्ये न दृश्यते एतेन स्वस्मात् योजितम् इति। तादृशाः अंशाः अन्येपि बहवः आगमिष्यन्ति, तान् अग्रे द्रक्ष्यामः। अस्तु। आम्, तर्हि चेरडादीनि वृत्तिविषये कुत्सनवाचिनी इति सिद्धान्तः अस्माभिः ज्ञातः। तैः कुत्सितानि कुत्सनैः इति समासः भवति इत्यपि ज्ञातः। ततः अत्र अग्रे प्रत्युदाहरणविचारः कर्तव्यः अस्ति। आमलकीतरेति इति कथयति व्याख्याता। मूले किमुक्तम्? मूले ततः पूर्वम् इतोपि एकम् अन्यत् प्रत्युदाहरणं चर्चितं वर्तते। किं कथयति? ज्ञः किं नाम सूत्रे ञोनेकाचो ह्रस्वः इत्युक्तं खलु। तत्र ज्ञः इति न पठ्यते यदि, तर्हि का पत्तिः? नाम ज्ञन्तस्य एव ह्रस्वः उक्तः खलु अनेकाचः इति चेत् ज्ञः इति नोच्येत, तर्हि ज्ञन्तभिन्नं यत् पदं वर्तते तस्यापि अनेकाचः ह्रस्वः स्यात्। तत् किं? तद्वर्तते दत्तातरा इत्यस्ति। अनयोः इयम् अतिशयेन दत्ता इति तत्र विग्रहः अवगन्तुं शक्यते। एवं खलु। अत्र वयं पश्यन्तः स्मः, तरा इति तरप्रत्ययः परतः वर्तते, परन्तु अनेकाचः यस्य ह्रस्वः कर्तव्यः सः ज्ञन्तः नास्ति। स तु किमन्तः वर्तते? आबन्तः वर्तते। तत्र आप् अन्ते वर्तते। अतः तत्र तस्य आपः अपि ह्रस्वः स्यात् यदि सूत्रे ज्ञः इति पदं न स्यात्। ज्ञः इति पदनिवेशेन तु दत्ता इति ञी भिन्नः प्रत्ययः वर्तते, टाप् इति कृत्वा ह्रस्वः न भवति। एवं किल। अपि तु सः दीर्घः आकारः टाब् रूपः तथैव तिष्ठति, दत्तातरा इति रूपं सिद्ध्यति। समीचीनम्। ततः अग्रे अपरं प्रत्युदाहरणं प्रस्तौति। भाषितपुंस्कात् किम् आमलकीतरा कुवलीतरा इत्युदाहरणद्वयम् इति प्रत्युदाहरणद्वयम् अत्र प्रदत्तं। नाम तत्र भाषितपुंसकादनुं स्त्रियाः पुंवदभाषितपुंसकादनुं समानाधि स्त्रियाः पुंवदभाषितपुंसकादनुं स्त्रियामपूर्णीप्रियादिषु इत्यस्मात् सूत्रात् भाषितपुंसकात् इति अनुवर्तनं स्वीकृतं खलु। तत् कुतः? तत् किमर्थम् इति चेत् तद् एतदर्थं यत् भाषितपुंस्कात् शब्दात् एव यत्र ज्ञी विहितः वर्तते तदन्तस्य एव अनेकाचः ह्रस्वः भवति। यत्र तु भाषितपुंस्कात् शब्दात् ञी न विहितः वर्तते, एवं किल, अथवा भाषितपुंस्कत्वं तस्य शब्दस्य नास्ति, तत्र तु अयं ह्रस्वः न प्रवर्तते। तर्हि तादृशं प्रत्युदाहरणं किं दत्तम्? आमलकीतरा कुवलीतरा इति। अत्र पश्यन्तु व्याख्यानं किं कथयति। आमलकीतरेति कथयति। आमलकीशब्दस्य वृक्षवाचित्वे नित्यस्त्रीलिङ्गत्वात् भाषितपुंस्कत्वाभावेन न ह्रस्वः इति भावः। नाम आमलकी इति शब्दः नित्यस्त्रीलिङ्गः भवति, तस्य लिङ्गान्तरे रूपं न भवति इति कृत्वा भाषितपुंस्कत्वमपि अस्य शब्दस्य नास्ति। भाषितपुंस्कत्वं यदि नास्ति तर्हि आमलकी इति शब्दात् तरप्रत्यये परतः आमलकी इति शब्दस्य ह्रस्वोऽपि न भवति। कुतः? आमलकी इत्यस्य भाषितपुंस्कत्वाभावात्। यदि तु सूत्रे भाषितपुंस्कात् इति न पठ्येत तर्हि आमलकी कुवली इत्यादीनां शब्दानां
तत्र भावे सत्यपि भाषितपुंसकत्वस्य अभावे सत्यपि ह्रस्वः स्यात्। अतः तत्र आमलकितरा कुवलितरा इत्यपि अनिष्टः प्रयोगः स्यात्, यस्तु नापेक्षितः इति। समीचीनं। तत्र आमलिकितरा इति एकं प्रत्युदाहरणमादाय अस्माभिः विचारः कृतः वर्तते। द्वितीयमपि प्रत्युदाहरणं कुवलितरा स्वयमेव व्याख्यात्रा अग्रे वक्ष्यते। परन्तु ततः पूर्वम् आमलिकितरा इत्यत्रैव कश्चन विचारः कर्तव्यः अस्ति। आमलिकितरा इति प्रत्युदाहरणे एव कश्चन विचारः अत्रैव अस्माभिः सम्पाद्यः अस्ति। कथयति आमलकी शब्दस्य नैव अग्रे कथयति। एषा पङ्क्तिः तु पठिता। ननु इत्यतः पश्यन्तु। ननु नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चरविदिषु इति किञ्चन सूत्रम् अस्माभिः सन्धिप्रकरणे पठ्यते। ननु नपदान्त इति सूत्रे भाष्ये तस्य सूत्रस्य महाभाष्यग्रन्थे बिम्बबदर्यामलकशब्दानां भाषितपुंस्कत्वावगमात् कथम् आमलकीशब्दस्य वृक्षविशेषे नित्यस्त्रीलिङ्गत्वम् इति अरुचेः आह। नाम द्वितीयं यत् प्रत्युदाहरणम् अत्र दत्तम् अस्ति खलु, तत्र तस्य प्रत्युदाहरणस्य किमपि प्रयोजनम् अस्ति। किम् एकमेव प्रत्युदाहरणं पर्याप्तं न भवति स्म वा? किम् आमलकीतरा, किमर्थं कुवलीतरा इति अन्यदपि उदाहरणं दत्तम् इत्येतत् तत्र तस्य काचित् अरुचिः वर्तते। प्रथमे उदाहरणे प्रथमस्य प्रत्युदाहरणत्वेन काचित् अरुचिः वर्तते, एवं खलु? नाम सः तस्य अरुचिः कुतः नाम तस्य शङ्का वर्तते यत् आमलकी इति शब्दः तत्र अभाषितपुंस्कः नास्ति, भाषितपुंस्कः एव वर्तते। अस्य प्रत्युदाहरणत्वं तदा युज्यते स्म यदि अयं शब्दः तत्र अभाषितपुंस्कः स्यात्। परन्तु अयं तु भाषितपुंस्कः अस्ति, अतः प्रत्युदाहरणत्वेन स्वीकर्तुं न शक्यते इति काचित् अस्य प्रत्युदाहरणत्वेन उपस्थापने अरुचिः वर्तते। पश्यन्तु पुनः पङ्क्तिम्। आमलकीशब्दस्य तत्र नाम नपदान्त इति सूत्रे भाष्ये बिम्बबदर्यामलकशब्दानां, बिम्बशब्दः, बदरीशब्दः, आमलक इति शब्दः च, एतेषां शब्दानां भाषितपुंस्कत्वावगमात्, नाम तत्रत्यं प्रसङ्गं दृष्ट्वा अस्माभिः एवं ज्ञायते यत् एतेषां शब्दानां भाषितपुंस्कत्वं वर्तते। तत्र आमलक इति शब्दः अपि पठितः चर्चितः नपदान्त इति सूत्रे। अतः भाषितपुंस्कत्वम् अस्य शब्दस्य वर्तते आमलकशब्दस्य इति कृत्वा कथयति अग्रे। कथम् आमलकीशब्दस्य वृक्षविशेषे नित्यस्त्रीलिङ्गत्वं, नाम अस्य नित्यस्त्रीलिङ्गत्वं नास्ति वृक्षविशेषार्थे। समीचीनम्। अतः एषः क्वचित् पुल्लिङ्गे अपि शब्दः दृश्यते इति कृत्वा अस्य भाषितपुंस्कत्वम् एव वर्तते। अतः भाषितपुंस्कत्वं यदि अस्य वर्तते तर्हि तु ह्रस्वयुक्तः प्रयोगः अपि अस्य स्यादेव, आमलकीतरा इति। समीचीनम्। अतः प्रथमे प्रत्युदाहरणे अरुचिवशात् तत्र अन्यत् प्रत्युदाहरणं कथयति। किं कथयति? कुवलितरेति कथयति। वृक्षविशेषे नित्यस्त्रीलिङ्गोऽयमिति भावः। कुवली इति शब्दः, एषः शब्दः वृक्षविशेषार्थे नित्यतया स्त्रीलिङ्गत्वं भजते इति। अतः अत्र
नित्यस्त्रीलिङ्गत्वात् तत्र ह्रस्वः न भवति। कुतः? अस्य भाषितपुंसकत्वं न जायते इति कृत्वा। अग्रे कथयति व्याख्याता, अमरस्तु कर्कन्धूर्बदरी कोली घोण्टा कुबलफेनिले इति नपुंसकत्वमाह। अमरः यदि कथयति तर्हि पुनः अत्र काचित् शङ्का जायते यत् कुवल इति शब्दः अपि तत्र नाम भाषितपुंसकत्वं न भजते, तस्य लिङ्गान्तरे अपि प्रवेशः वर्तते इत्यर्थः। किं कथितवान्? कर्कन्धूर्बदरी कोली घोण्टा कुबलफेनिले इति नपुंसकत्वमाह। कुबलफेनिले इत्यत्रैव पश्यन्तु, कुबलञ्च फेनिलञ्च कुबलफेनिले इति नपुंसकलिङ्गे प्रथमाविभक्तेः द्विवचने भवति। अस्तु, नपुंसकत्वं स्यान्नाम, परन्तु भाषितपुंसकत्वं तु नास्ति, नाम पुंलिङ्गे तु रूपं नास्ति इति कृत्वा अत्र आपत्तिः न स्यात् इति भाति। अस्तु, इति एतावान् विशेषः तत्र घरूपकल्पप इति सूत्रगतः वर्तते। एतावान् एव विषयः अद्यतनपाठे अस्मिन् अस्माभिः पठ्यते। इतः अग्रिमं सूत्रमादाय अग्रिमे पाठे वयम् उपस्थिताः भविष्यामः। एतावता तत्र समासाश्रयविधिप्रकरणस्य द्वितीयः एषः पाठः समाप्तः भवति। अत्रैव मङ्गलं क्रियते।